इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुरुषोत्तम शर्मा। आदौ मुख्यवार्ताः। विदेशसचिवः विक्रम मिसरी अद्य सर्वदलीय प्रतिनिधिमण्डलं सम्बोधितवान्। ध्येयं यत् सिन्दूराभियानविषये कूटनीतिकदृष्ट्या भारतेन विदेशं प्रति सर्वदलीय प्रतिनिधयः प्रेष्यन्ते। प्रधानमन्त्री नरेन्द्रमोदी प्रावोचत् यत् भारतस्य स्वास्थ्यपरिष्कारः विकासयुतां संरचनां प्रस्तौति। केन्द्रीय कृषक कल्याणमन्त्री शिवराजसिंह चौहानः अवदत् यत् सर्वकारस्य विशिष्टम् अवधानं विज्ञानाधारित कृषि संरचना संवर्धयितुं वर्तते। सीमसुरक्षाबलेन घोषितं यत् पञ्जाबसीमां समेत्य 3 संयुक्तसैन्यस्थात्रेषु बीटिंग रिट्रीट इति समारोहः अद्य पुनः आरभते। अपि च IPL क्रिकेट स्पर्धामालिकायाम् अद्य चेन्नई सुपर किंग्स दलस्य सामुख्यं राजस्थान रॉयल्स दलेन सह भविष्यति। अथ वार्ताः विस्तरेण। विदेशसचिवः विक्रम मिसरी अद्य सर्वदलीय संसदः सदस्येभ्यः सूचनाम् अयच्छत्। ध्येयं यत् सिन्दूराभियानविषये कूटनीतिकदृष्ट्या भारतेन विदेशं प्रति सर्वदलीय प्रतिनिधयः प्रेष्यन्ते। सर्वकारेण ऑपरेशन सिन्दूर प्रक्रमे पाकिस्तानाप्रायोजित आतंकवादं विरुध्य भारतस्य नीतिं विचारं च विभिन्नदेशेषु प्रचारयितुं सर्वदलीय प्रतिनिधिमण्डलं प्रेषयिष्यते इति घोषणा भारतेन पूर्वमेव कृतास्ति। एतादृशं 7 प्रतिनिधिमण्डलं संयुक्तराष्ट्र सुरक्षा परिषदः सदस्यसमेतं प्रमुखसहभागिदेशानां भ्रमणं करिष्यति। अवधेयं यत् 69 सदस्ययुतं संसदीय प्रतिनिधिमण्डलं मे मासस्य 23 दिनाङ्कात् जून मासस्य 1 दिनाङ्कं यावत् 22 देशानां भ्रमणं करिष्यति। प्रतिनिधिमण्डलं अमेरिका, ब्रिटेन, फ्रांस, जर्मनी, जापान, सऊदी अरब, ब्राजील सहितेषु नैकेषु देशेषु भ्रमणं करिष्यति। मण्डलस्य नेतृत्वकर्तृषु सांसदेषु शशि थरूरः, रविशंकर प्रसादः, संजय झा, बैजयंत पंडा, कनिमोझी, करुणानिधिः, सुप्रिया सूले, श्रीकांत सिंधे च सम्मिलिताः सन्ति। प्रतिनिधिमण्डलेन आतंकवादं विरुध्य भारतस्य एकीकृत प्रवृत्तिः, शून्य सहनशीलता भावस्य च नीतिः तत्र प्रसारयिष्यते। प्रधानमन्त्री नरेन्द्रमोदी 78तमां विश्व स्वास्थ्य महासभां प्रावोचत् यत् स्वस्थ विश्वस्य भविष्यः समावेशे, एकीकरणे, सहयोगे च आश्रितो वर्तते। जिनेवायाम् आयोजितं सत्रं दृश्यांकनमाध्यमेन सम्बोधयन् तेनोक्तं यत् भारतस्य स्वास्थ्यपरिष्कारः समानताधारिताय विश्वाय सततविकासयुतां संरचनां प्रस्तौति। श्रीमोदिना भारतस्य स्वास्थ्यकल्याणकेन्द्राणां विशालतन्त्रं 80,500 जनेभ्यः निःशुल्कम् आयुष्मान भारत स्वास्थ्यागोपयोजना प्रभृति विषयाः उल्लेखिताः। Inclusion is at the core of India's health reforms. We run Ayushman Bharat, the world's largest health insurance scheme. It covers 580 million people and provides free treatment. This program was recently extended to cover all Indians above the age of 70 years. We have a network of thousands of health and wellness centers. They screen and detect diseases such as cancer, diabetes, and hypertension. Thousands of public pharmacies provide high quality medicines at far less than the market price. प्रधानमन्त्रिणा स्वास्थ्य अभिज्ञानपत्र दूरभाषिकौषध प्रणाली अपि रेखाङ्किते। याभिः 40,300 परामर्शाः सम्भवाः अभवन्। प्रधानमन्त्रिणा विश्वस्वास्थ्यसंघटनस्य महामारी सन्धि प्रगतिः प्रशंसिता। वैश्विकसहयोगाय भारतस्य प्रतिबद्धता च पुष्टीकृता। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। केन्द्रीय कृषक कल्याण मंत्री शिवराज सिंह चौहानः अद्य कृषि विश्वविद्यालयस्य कुलपतीनाम् आचार्याणां छात्राणां च
राष्ट्रव्यापी विकसित कृषि संकल्प अभियाने सम्मेलितुं साग्रहम् आह्वानम् अकरोत्। इदं हि कृषि संकल्प अभियानम् अस्य मासस्य 29 दिनाङ्कात् आरप्स्यते। नवदेहल्यां कृषि विश्वविद्यालयानां कुलपतीनां भारतीय कृषि अनुसंधान परिषद संस्थानानां निदेशकानां सम्मेलनं सम्बोधयन् श्री चौहानः अवदत् यत् सर्वकारस्य विशिष्टम् अवधानं विज्ञानाधारित कृषि परिवर्तनं संवर्धयितुं वर्तते। भारतीय कृष्यनुसंधान परिषद कृषेः मन्दिरमिति अपि चौहानेन कथितम्। इयं परिषद अनुसंधानस्य दिशि कृषकाणां कृषिविषयक आवश्यकतानां च समुचित प्रकारेण मार्गदर्शनं करोति। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य एकस्मिन् उपवेशने पर्यटनक्षेत्रस्य प्रगतिः समीक्षिता। एतस्मिन् उपवेशने पर्यटनमन्त्री गजेन्द्र शेखावतः, पर्यटनराज्यमन्त्री सुरेशगोपी, अन्ये च वरिष्ठाधिकारिणः सम्मिलिताः आसन्। सीमासुरक्षाबलेन घोषितं यत् पञ्जाबसीमां समेत्य 3 संयुक्तसैन्यस्थात्रेषु बीटिंग रिट्रीट इति समारोहः अद्य पुनः आरभते। सीमासुरक्षाबलानुसारं समारोहे अद्य वार्तासमवायानां कर्मिभ्यः विशेषरूपेण प्रवेशानुमतिः वर्तते। सामान्यजनेभ्यः समारोहः श्वः प्रवेशानुमतिः भविष्यति। अवधेयं यत् अटारी हुसैनीवाला सादकी चेति संयुक्त सैन्यस्थात्रेषु बीटिंग रिट्रीट इति समारोहः अस्य मासस्य 8 दिने सामान्यजनेभ्यः निरसितः आसीत्। केन्द्रीय विद्युत् मन्त्रिणा मनोहरलालेन ऊर्जा सुरक्षा साम्प्रतिकेषु महत्वपूर्ण समाह्वानेषु अन्यतमरूपेण रेखाङ्किता। ब्राजीलदेशे ब्रिक्स राष्ट्राणाम् ऊर्जामन्त्रिणाम् उपवेशने भारतीय प्रतिनिधिमण्डलस्य नेतृत्वं विदधता तेन स्वच्छोर्जसः क्षेत्रे भारतस्य उपलब्धयः प्रदर्शिताः। श्री मनोहरलालेन ऊर्जोत्पादनस्य विस्तारे नवीकरणीयोर्जसाम् अथ हरित हाइड्रोजन इत्येतेषु संवर्धनाय भारतस्य 10 वर्षाणां प्रगतिः प्रस्तुता। Over the past decade, India's electricity capacity has grown by 90%, reaching 475 gigawatt as of March 2025, and is projected to reach 900 gigawatt by 2032. This growth has been driven by a significant shift towards non-fossil fuel resources, with renewable and other clean energy consistently outpacing thermal capacity additions. इदम् उपवेशनम् ऊर्जा संवर्धने सतत विकासे च समेकित निर्णयेन सह सम्पन्नम्। दिल्ल्याः मुख्यमन्त्री रेखा गुप्ता अद्य तालकटोरा क्रीडाङ्गणे ऐषमः दिल्ली क्रीडायाः उद्घाटनं कृतवती। अत्रावसरे तया उक्तं यत् प्रशासनेन क्रीडकेभ्यः द्विगुणितराशिः आवण्टितः, येन क्रीडकेभ्यः पुरस्कारव्यवस्था, आधारभूतसंरचनायाः च व्यवस्था भविष्यति। दिल्ली गेम्स दिल्ली का प्रेम है। खिलाड़ियों को वो सारी सुविधाएं मिलनी चाहिए जो कि उनके लिए अनिवार्य है। दिल्ली के खिलाड़ियों को सुविधाएं ना मिलने के कारण उन्हें अन्य राज्यों में जाकर के अपना नाम रजिस्टर करवाना पड़ता था। हम स्टूडेंट्स को वो सारी सुविधाएं देंगे, युवाओं को वो सारी खेलों की सुविधाएं देंगे ताकि दिल्ली का खिलाड़ी दिल्ली के साथ रहे और दिल्ली का नाम रोशन करे। महाराष्ट्रे अद्य राष्ट्रवादी कांग्रेस पार्टीति दलस्य वरिष्ठनेता छगन भुजबलः मुम्बय्यां महायुति प्रशासनस्य मन्त्रिरूपेण गोपनीयतायाः शपथवचनं स्वीकृतवान्। राज्यपालेन सीपी राधाकृष्णेन राजभवने तस्मै पदगोपनीयतायाः शपथवचनं प्रतिज्ञापितम्। शपथग्रहण समारोहे मुख्यमन्त्री देवेन्द्र फडणवीसः, उपमुख्यमन्त्रिणौ एकनाथ शिन्दे, अजीत पवारश्च उपस्थितौ आस्ताम्। प्रधानमन्त्री नरेन्द्र मोदी गुरुवासरे राजस्थानस्य बीकानेर स्थिते देशनोक स्थलात् 3,100 अमृतभारत स्थासनानाम् उद्घाटनं करिष्यति। अमृतभारत स्थासन योजनायाः अन्तर्गतम् एतानि स्थासनानि आधुनिक सौविध्ययुतानि विविध सिटी सेंटर अर्थात् नगरकेन्द्ररूपेण पुनः विकसितानि। अत्र क्षेत्रीय संस्कृतिः रिक्थं च प्रदर्शयिष्यन्ते। IPL इति इंडियन प्रीमियर लीग इत्येषां स्पर्धायाम् अद्य राजधान्यां नवदिल्ल्याम् अरुण जेटली क्रीडाङ्गणे चेन्नई सुपर किंग्स दलस्य सामुख्यं राजस्थान रॉयल्स दलेन समं सायं 7:30 भविष्यति। इति वार्ताः।